अथ 9. सर्गः। एवमुक्ता तु कैकेयी क्रोधेन ज्वलितानना दीर्घमुष्णम् विनिश्वस्य मन्थरामिदमब्रवीत्। अद्य राममितः क्षिप्रम् वनम् प्रस्थापयाम्यहम्। यौवराज्येन भरतम् क्षिप्रमद्याभिषेचये। इदम् त्विदानीम् सम्पश्य केनोपायेन साधये। भरतः प्राप्नुयाद्राज्यम् न तु रामः कथञ्चन। एवमुक्ता तु सा देव्या मन्थरा पापदर्शिनी रामार्थमुपहिंसन्ती कैकेयीमिदमब्रवीत्। हन्तेदानीम् प्रपश्यत्वम् कैकेयी श्रूयताम् वचः। यथा ते भरतो राज्यम् पुत्रः प्राप्स्यति केवलम्। किम् न स्मरसि कैकेयी स्मरन्ती वा निगूहसे। यदुच्यमानमात्मार्थम् मत्तस्त्वम् श्रोतुमिच्छसि। मयोच्यमानम् यदि ते श्रोतुम् छन्दो विलासिनी। श्रूयतामभिधास्यामि श्रुत्वा चैतद्विधीयताम्। श्रुत्वैवम् वचनम् तस्या मन्थरायास्तु कैकेयी। किञ्चिदुत्थाय शयनात् स्वास्तीर्नादिदमब्रवीत्। कथयस्व ममोपायम् केनोपायेन मन्थरे। भरतः प्राप्नुयाद्राज्यम् न तु रामः कथञ्चन। एवमुक्ता तदा देव्या मन्थरा पापदर्शिनी रामार्थमुपहिंसन्ती कैकेयीमिदमब्रवीत्। पुरा देवासुरे युद्धे सह राजर्षिभिः पतिः अगच्छत्वामुपादाय देवराजस्य साह्यकृत्। दिशमास्थाय कैकेयी दक्षिणान् दण्डकान् प्रति। वैजयन्तमिति ख्यातम् पुरम् यत्र तिमिध्वजः। सशम्बर इति ख्यातः शतमायो महासुरः। ददौ शक्रस्य सङ्ग्रामम् देवसङ्घैर्निर्जितः। तस्मिन्महति सङ्ग्रामे पुरुषान् क्षतविक्षतान्। रात्रौ प्रसुप्तान् घ्नन्ति स्म तरसापास्य राक्षसाः। तत्राकरोन्महायुद्धम् राजा दशरथस्तदा। असुरैश्च महाबाहुः शस्त्रैश्च शकलीकृतः। अपवाह्यत्वया देवि सङ्ग्रामान्नष्टचेतनः। तत्रापि विक्षतः शस्त्रैः पतिस्ते रक्षितस्त्वया। तुष्टेन देन दत्तौ ते द्वौ वरौ शुभदर्शने। सत्त्वयोक्तः पतिर्देवि यदेच्छेयम् तदा वरम्। गृह्णीयान्तु तदा भर्तस्तथेत्युक्तम् महात्मना। अनभिज्ञाह्यहम् देवि त्वयैव कथितम् पुरा। कथैषा तव तु स्नेहान् मनसा धार्यते मया। रामाभिषेकसम्भारान्निगृह्य विनिवर्तय। तौ च याचस्व भर्तारम् भरतस्याभिषेचनम्। प्रव्राजनम् तु रामस्य वर्षाणि च 14। 14 हि वर्षाणि रामे प्रव्राजिते वनम्। प्रजाभावगतस्नेहस्थिरः पुत्रो भविष्यति। क्रोधागारम् प्रविश्याद्य क्रुद्धे वाश्वपतेः सुते। शेष्वानन्तर्हितायाम् त्वम् भूमौ मलिनवासिनी। मास्मैनम् प्रत्युदीक्षेथा मा चैनमभिभाषथाः। रुदन्ती पार्थिवम् दृष्ट्वा जगत्याम् शोकलालसा। दयिता त्वम् सदा भर्तुरत्तमेनास्ति संशयः। त्वत्कृते च महाराजो विषेदपि हुताशनम्। न त्वाम् क्रोधयितुम् शक्तो न क्रुद्धाम् प्रत्युदीक्षितुम्। तव प्रियार्थम् राजा तु प्राणानपि परित्यजेत्। न ह्यतिक्रमितुम् शक्तस्तव वाक्यम् महीपतिः। मन्दस्वभावे बुद्ध्यस्व सौभाग्यबलमात्मनः। मणिमुक्ता सुवर्णानि रत्नानि विविधानि च। दद्याद्दशरथो राजा मास्मतेषु मनः कृताः। यौ तौ देवासुरे युद्धे वरौ दशरथो ददौ। तौ स्मारय महाभागे सोऽर्थो न त्वाक्रमेदति। यदा तु ते वरम् दद्यात् स्वयमुत्थाप्य राघवः। व्यवस्थाप्य महाराजम् त्वमिमम् वृणुया वरम्। रामप्रव्रजनम् दूरम् 9 वर्षाणि 5 च। भरतः क्रियताम् राजा पृथिव्याम् पार्थिवर्षभ। 14 हि वर्षाणि रामे प्रव्राजिते वनम्। रूढश्च कृतमूलश्च शेषम् स्थास्यति ते सुतः। रामप्रव्राजनम् चैव देवि याचस्वतम् वरम्।
एवम् सेत्स्यन्ति पुत्रस्य सर्वार्थास्तव कामिनी एवम् प्रव्राजितश्चैव रामो भविष्यति भरतश्च गतामित्रस्तव राजा भविष्यति येन कालेन रामश्च वनात् प्रत्यागमिष्यति अन्तर्बहिश्च पुत्रस्ते कृतमूलो भविष्यति सङ्गृहीतमनुष्यश्च सुहृद्भिः साकमात्मवान् प्राप्तकालम् तु मन्येऽहम् राजानम् वीतसाध्वसा रामाभिषेकसङ्कल्पान् निगृह्य विनिवर्तय अनर्थमर्थरूपेण ग्राहिता सा ततस्तया हृष्टा प्रतीता कैकेयी मन्थरामिदमब्रवीत् सा हि वाक्येन कुब्जायाः किशोरीवोत्पथम् गता कैकेयी विस्मयम् प्राप्य परमदर्शना प्रज्ञाम् तेनावजानामि श्रेष्ठे श्रेष्ठाभिधायिनी पृथिव्यामसि कुब्जानामुत्तमा बुद्धिनिश्चये त्वमेव तु ममार्थेषु नित्ययुक्ता हितैषिणी नाहम् समवबुद्ध्येऽहम् कुब्जे राज्ञश्चिकीर्षितम् सन्ति दुःसंस्थिताः कुब्जा वक्राः परमपापिकाः त्वम् पद्ममिव वातेन सन्नता प्रियदर्शना उरस्तेऽभिनिविष्टम् वै यावत् स्कन्धात् समुन्नतम् अधस्ताच्चोदरम् शान्तम् सुनाभमिव लज्जितम् प्रतिपूर्णम् च जघनम् सुपीनौ च पयोधरौ विमलेन्दुसमम् वक्त्रमहो राजसि मन्थरे जघनम् तव निर्मृष्टम् रशनादामभूषितम् जङ्घे भृशमुपन्यस्ते पादौ च व्यायताबुभौ त्वमायताभ्याम् सख्येभ्याम् मन्थरे क्षौमवासिनी अग्रतो मम गच्छन्ति राजसेतीव शोभने आसन्याः शम्बरे मायाः सहस्रमसुराधिपे हृदये ते विनिष्टास्ता भूयश्चान्याः सहस्रशः तदेव स्थगु यद्दीर्घम् रथघोणमिवायतम् मतयः क्षत्रविद्याश्च मायाश्चात्र वसन्ति ते अत्र तेऽहम् प्रमोक्ष्यामि मालाम् कुब्जे हिरण्मयीम् अभिषिक्ते च भरते राघवे च वनम् गते जात्येन च सुवर्णेन सुनिष्टप्तेन सुन्दरी लब्धार्था च प्रतीता च लेपयिष्यामि ते स्थगू मुखे च तिलकम् चित्रम् जातरूपमयम् शुभम् कारयिष्यामि ते कुब्जे शुभान्याभरणानि च परिधाय शुभे वस्त्रे देवतेव चरिष्यसि चन्द्रमाह्वयमानेन मुखेनाप्रतिमानना गमिष्यसि गतिम् मुख्याम् गर्वयन्ती द्विषज्जने तवापि कुब्जाः कुब्जायाः सर्वाभरणभूषिताः पादौ परिचरिष्यन्ति यथैव त्वम् सदा मम इति प्रशस्यमाना सा कैकेयीमिदमब्रवीत् शयानाम् शयने शुभ्रे वेद्यामग्निशिखामिव गतोदके सेतुबन्धो न कल्याणि विधीयते उत्तिष्ठ कुरु कल्याणम् राजानमनुदर्शय तथा प्रोत्साहिता देवी गत्वा मन्थरया सह क्रोधागारम् विशालाक्षी सौभाग्यमदगर्विता अनेकशतसाहस्रम् मुक्ताहारम् वराङ्गना अवमुच्य वरार्हाणि शुभान्याभरणानि च तदा हेमोपमा तत्र कुब्जा वाक्यवशम् गता संविश्य भूमौ कैकेयी मन्थरामिदमब्रवीत् इह वामामृताम् कुब्जे नृपाया वेदयिष्यसि वनम् तु राघवे प्राप्ते भरतः प्राप्स्यते क्षितिम् सुवर्णेन न मे ह्यर्थो न रत्नैर्न च भोजनैः एष मे जीवितस्यान्तो रामो यद्यभिषिच्यते अथो पुनस्ताम् महिषीम् महीक्षितो वचोभिरत्यर्थमहापराक्रमैः उवाच कुब्जा भरतस्य मातरम् हितम् वचो राममुपेत्य चाहितम् प्रपत्स्यते राज्यमिदम् हि राघवो यदि ध्रुवम् त्वम् ससुता च तप्स्यसे ततो हि कल्याणि यतस्व तत्तथा यथा सुतस्ते भरतोऽभिषेक्ष्यते तथातिविद्धा महिषीति कुब्जया समाहता वागिषुभिर्मुहुर्मुहुः विधाय हस्तौ हृदयेति विस्मिता शशंस कुब्जाम् कुपिता पुनः पुनः यमस्य वामाम् विषयम् गतामितो निशम्य कुब्जे प्रतिवेदयिष्यसि
वनम् गते वा सुचिराय राघवे समृद्धकामो भरतो भविष्यति अहम् हि नैवास्तरणानि न स्रजो न चन्दनम् नाञ्जनपानभोजनम् न किञ्चिदिच्छामि न चेह जीवनम् न चेदितो गच्छति राघवो वनम् अथैव मुक्त्वा वचनम् सुदारुणम् निधाय सर्वाभरणानि भामिनी असंस्कृतामास्तरणेन मेदिनीम् तदाधिशिष्ये पतितेव किन्नरी उदीर्ण संरम्भतमो वृतानना तदावमुक्तोत्तममाल्यभूषणा नरेन्द्रपत्नी विमना बभूव सा तमो वृताद्यौरिव मग्नतारका इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 9मः सर्गः।